ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात् कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरो। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। विभक्ति वल्लरी नाम अस्मिन् पुस्तके किञ्चित् वाक्यानि वाक्यपरिवर्तनं दृष्टवन्तः। चिन्तयामि गृहपाठः दत्तः इति कृतवन्तः। आं महोदय। किं वाक्यं? 22 to 23 चत्वारि वाक्यानि। द्वाविंशतितः पञ्चविंशति पर्यन्तं चत्वारि वाक्यानि। पितामही डैश उक्त्वा बालान् तोषयति। पितामही डैश उक्त्वा किं करणीयं वाक्यस्य अन्यलकारे कर्मणि वा इष्टप्रत्ययान्तमपि प्रयुज्य द्वादश वाक्यानि। वदतु कोऽपि। पितामही डैश उक्त्वा बालान् तोषयति। तोषयति जानीमः धातुः दुष्धातोः किं निजन्तरूपं किल? तुष्धातोः निजन्तरूपं। कस्मिन् गणे वर्तते तुष्धातुः? तुष्यति इति रूपं। तुष्यति इति रूपं चेत् कस्य गणस्य धातुः? दिवादिगणस्य धातुः। अतः तुष्यति इति रूपं तस्य निजन्तरूपं तोषयति इति। तोषयति इत्युक्ते किम्? तोषयति, सन्तोषयति। Making somebody happy. Pleasing.
बालान् तोषयति कः कः तोषयति पितामही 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 इति ईकारान्त शब्दः पितामही तोषयति कान् तोषयति बालान् बालान् तोषयति तोषयति बालान् तोषयति किं कृत्वा कथाः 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 उक्त्वा उक्त्वा कृपया पश्यतु यत्र त्वाप्रत्ययान्तम् अव्ययं भवति इति जानीमः किल त्वात्वसन्तोषणः सूत्रेण यत्र त्वान्तं प्रयुज्यते तत्र तत्र कर्म भवति अतः कथाः इति कर्म पदम् द्वितीया विभक्तिः तत्र कथाः इति बहुवचनम् आकारान्तरूपत्वात् कथाः इति प्रथमा विभक्तेः बहुवचनरूपं द्वितीयाः अपि समानं दृश्यते किल कथाः न तु प्रथमा द्वितीया एव द्वितीया बहुवचनम् इदानीं वदतु अतः पितामही कथाः उक्त्वा बालान् पोषयति कर्तरि लट् कर्तरि लट् लकारे कथाः दत्तमस्ति कथाः उक्त्वा पितामही बालान् तोषयति लङ् लकारे कथाः उक्त्वा पितामही बालान् अतोषयत् अथवा तोषितवती तवतु प्रत्यय लोट् लकारे कथाः उक्त्वा पितामही बालान् तोषयतु लिङ् लकारे कथाः उक्त्वा पितामही बालान् तोषयेत् कर्मणि प्रयोगे लट् लकारे कथाः उक्त्वा पितामह्या बालाः तोष्यते तोषी धातु अत्र लङ् लकारे कथाः उक्त्वा पितामह्या बालाः अतोष्यत अथवा तुष्टाः यदि सम्यक् अथवा न जानामि वदतु कथाः उक्त्वा पितामह्या बालाः तुष्टाः कथाः उक्त्वा बालाः तोषिताः न तु तुष्टाः तोषिताः भवति किल तोषी इति धातोः तान्तरूपं तोषिताः लोट् लकारे कथाः उक्त्वा पितामह्या बालाः तोष्यताम् लिङ् लकारे कथाः उक्त्वा पितामह्या बालाः तोष्येत बालाः बहुवचनम् अस्ति अतः तोष्येरन् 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 सम्यक् एव तोष् प्लस् तोषी प्लस् तोष्येरन् इति रूपम् तद्वत् कृतं सर्वं कृतं किल तवतु तोषितवती इति तोषिताः त प्रत्ययम् अत्र तुष् धातुः तोषि धातुः निजन्तत्वात् सकर्मकः भवति यद्यपि तुष् धातुः अकर्मकः तथापि निजन्तरूपं पूर्ववर्गे दृष्टं किल निजन्तानां धातूनां निजन्तरूपाणाम् अकर्म धातूनाम् अपि सकर्मकत्वं भवति निजन्तत्वात् तोषयति अतः बालान् अस्ति यदि बालाः तुष्यति बालान् तोषयति बालाः तुष्यति बालाः आर प्लीज satisfied they are happy बालाः तुष्यति बालान् तोषयति पितामही तत्र कर्ता भवति
भवन्तः सर्वे स्मरन्तः निजन्त कर्तरि ण्यन्त कर्तरि अन्यन्त इति कुत्र अस्माभिः दृष्टं चिन्तयामि इट् प्रकरणे दृष्टवन्तः किल एकं सूत्रमपि अस्ति तत्र ण्यन्त रूपम् अन्यन्त इति यदा अन्यन्त रूपे यत् कर्ता भवति तत् ण्यन्त रूपे कर्म भवति इति दृष्टं निजन्त विषये अपि निजन्त प्रकरणे एव दृष्टम् अन्यन्त कर्तरि ण्यन्ते कर्म भवति इति स्मरन्ति वा सर्वे न ओके द्वितीयवाक्यम् अद्य डैश् पठितुं मम उत्साहः अस्ति पाठान् वदतु महोदय भवान् वदतु सो अद्य पाठान् पठितुं मम उत्साहः नास्ति नास्ति वा नास्ति न अस्ति वा पाठान् पठितुम् उत्साहः नास्ति उत्साहः नास्ति उत्साहयामि उत्साहयामि अत्र पश्यतु अत्र द्विवचने अस्ति मम कथम् अद्य कक्षा उत्साहः भवति इति पश्यामः अतः कृपया पश्यतु किञ्चित् क्रियापदं लिखामि दृष्ट्वा वदतु तस्य अन्यन्तरूपं लिखामि ण्यन्तरूपं वदतु यथा आलिङ्गति इति क्रियापदमस्ति आलिङ्गति आपूर्वकलिङ्गधातोः रूपं तस्य आलिङ्गति इति अन्यन्तरूपम् आलिङ्गति निजन्तरूपं कोऽपि आलिङ्गति इति अन्यन्तरूपं न तु निजन्तरूपम् अन्यन्तम् इत्युक्ते न ण्यन्तम् अन्यन्तम् वयं जानीमः निच् इति गणविकरणः दशमगणीयः गणविकरणं न तु गणविकरणः नाम गणविकरणं वक्तुं शक्यते दशमगणे चुरादिगणधातूनाम् एव भवति किल निच् प्रत्ययः चुरादिगणधातु यथा भुवादिगणानां शब् भवति तद्वत् चुरादिगणधातूनां गणविकरणप्रत्ययः भवति निच् योजयित्वा रूपं भवति तोरयति ताडयति इति रूपाणि स्वार्थे वा प्रेरणार्थे वा तद् वक्तुं न शक्यते स्थितिं दृष्ट्वा कुत्र प्रयुज्यते कुत्र प्रसङ्गं दृष्ट्वा एव वक्तुं शक्यते स्वार्थे भवति वा प्रेरणार्थे भवति वा किन्तु पाठयति बोधयति खादयति इति यदा प्रयुज्यते तत्र दृढेन वक्तुं शक्यते प्रेरणार्थे एव प्रयुज्यते इति तदेव प्रेरणार्थे निच् इति अस्माभिः कथ्यते अतः स्वार्थे निच् भवति अथवा प्रेरणार्थे अन्येषां धातूनाम् अन्यगणधातूनाम् अत्र आलिङ्गति इति अन्यन्तरूपं धातुरूपं दृष्ट्वा एव क्रियापदं दृष्ट्वा एव वक्तुं शक्यते अत्र अस्य धातुः यः धातुः अत्र अस्ति प्रयुज्यते तत् चुरादिगणधातुः न भवति किमर्थं न भवति चुरादिगणे ताडयति चोरयति इति रूपाणि किल आलिङ्गति इति अस्ति अत्र अतः अन्यन्तरूपमेव अन्यन्तरूप
धातोः निजन्तरूपं कथं भवति तदेव प्रश्नः वदतु। निच् योजयित्वा धातु आलिङ् धातुः कः धातुः इति जानन्ति किल? लिङ्ग लिङ् लिङ्ग आपूर्वक लिङ् तदपि न धातु लिङ् तदपि न लिङ् तदपि क्रियापदं दृष्ट्वा वक्तुं शक्यते। धातु लिहि भवति, लिहि इति इति धातुः इदित्वात् किं भवति? नुम नुम नुं भवति। अनन्तरम् अपदान्तनकारस्य पश्चापदान्तस्य जरि इति अनुस्वारः, अनुस्वारस्य ययि परस्य परस्व तेन लिङ् इति रूपम्। अतः धातु लिगि भवति, लिग् तस्य रूपमेव आलिङ्गति। धातु लिङ् प्रथमगणे वा अथवा चतुर्थगणे क्षम्यतां द्वितीयादिगणे भवितुम् अर्हति। प्रथमगणधातुः वा अथवा चतुर्थादिगण तत्तु द्रष्टव्यं। भवतु कुत्रापि चिन्ता नास्ति। निच् योजयित्वा आलिङ्गी आलिङ्गी निच् निच् योजयित्वा निश्चोदयित्वा आलिङ्गी प्लस् शप् रूपं वदतु। शप् प्लस् तिप् शप् प्लस् तेन आलिङ्गयति आलिङ्गयति इति रूपम्। आलिङ्गति आलिङ्गयति। आस्वदते आस्वदते इति अन्यन्तरूपम्। आस्वदयति कः धातुः स्वद् अत्र पूर्वक स्वद् धातु स्वद्यते धातुः श्वद् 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 इति धातुः धात्वादेशे सः तेन स्वद् भवति। कस्मिन् गणे वर्तते? स्वद् धातुः प्रथमगणे वा अथवा चतुर्थादिगणे किल? शप् अथवा श भवति किल? द्वादिगणे एव वर्तते, उपादिगणे एव वर्तते श्वद्। आत्मनेपदी धातुः अथवा आस्वदते इति। आस्वदते तस्य निजन्तरूपं आस्वद्यते स्वद्यते। स्वादि निच् योजयित्वा स्वादयति आस्वाद्यति निश्चोदयित्वा स्वादी भवति। स्वादी स्वादे स्वादै स्वादय स्वादयति आस्वादयति इति रूपम्। आस्वादयति विचश्च सूत्रेण कर्तव्यभिप्राय क्रियापले आत्मनेपदी परगामी क्रियापले परस्मैपदी अपि भवति। अवलोकते इति अन्य धातुः अस्ति। अवलोकते धातुः लोक् धातुः। लोकते लोक्यते लोकन्ते इति रूपम्। लोकृ चिन्तयामि। लोकृ इति धातुः औपदेशिकरूपं लोकृ इति। कस्मिन् गणे वर्तते? भ्वादिगणे एव। अवलोक चुरादिगणे अपि अस्ति, किन्तु अवलोकते इति अत्र लोकते एव दृश्यते किल? अतः अन्यन्तरूपम् अवलोकते, अतः द्वादिगणे एव वर्तते। तस्य निजन्तरूपं प्रेरणार्थे अवलोकयति इति रूपम्। अवलोकयति तद्वत् आलोचते धातुः लोचनं लोचनाभ्यां विगीनाभ्यां दर्पण लोचृ इति धातुः दर्शने इत्यर्थे प्रयुज्यते। भ्वादिगणे आत्मनेपदी धातुः एव। तस्य अवलोचयते आलोचयति अथवा आलोचयते। आलोचते आलोचयति। आक्रोशति क्षम्यताम् आक्रोशति धातुः आक्रोशयति कृष् धातु कुत्र वर्तते? कस्मिन् गणे? सुलभतया वक्तुं शक्यते। धातोः रूपं दृष्ट्वा एव कृष् इति धातुः क्रो भवति।
भुवादिगणस्य धातुः एव भुवादिगण भुवादि गणे एव भवति, अन्ये गणे इति भवति, तर्हि कुरु कथं कुरो भवति? यदि धातुः अन्ये गणे वर्तते कस्मिंश्चित् गणे अपि, दिवादिगणे वा तुदादिगणे वा कस्मिंश्चित् गणे तत्र कुरु कथं कुरो भवति? शप् परे एव अङ्गकार्य भवति किल, गुणाङ्गकार्य। अतः भुवादिगणे इति दृढेन वक्तुं शक्यते। तत्र चिन्तां विना आक्रोशति यजन्तरूपं क्रोशयति आक्रोशयति आक्रोशयति आक्रोशयति, क्रोशी क्रोशय क्रोशयति इति रूपम्। आनन्दति धातुः नन्द नदी इति नदी। औपदेशिकरूपं नदी। इति धातु इति धातु धात्वादेशे नोनः अनन्तरं नुम् आगतम्। नन्दी नन्दे नन्दय रूपं नन्दयति आनन्दयति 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 इति रूपम्। इदानीं पिनष्टि इति धातुः क्रियापदं। पिनष्टि कस्मिन् गणे वर्तते? धातुरूपं दृष्ट्वा वक्तुं शक्यते। पिनष्टि कुत्र वर्तते, कस्मिन् गणे? धातु ईषत् कठिनं भवति यद्यपि वक्तुं शक्यते। पिन इति श्नं विकरणाः धातुः। पृष्ठस्य पेषणम् इति वदामः किल, अर्चनादि आरक्यते पृष्ठस्य पेषणं, पौडर मेकिंग पौडरिंग, पृष्ठस्य पेषणं, पृष्ठ संचूर्णे अर्थे हिंसायामपि अर्थे अपि प्रयुज्यते। रुदादिगण धातुः तस्य पृष् प्लस् श्नं, श्नं कुत्र भवति? अत्र भवति श्नं गणविकरणः वित् दत्ति, तेन किं भवति? पि न पिनश् लस्ति स्तुत्तं कृत्वा पिनष्टि इति रूपम्। पिनष्टि तस्य नौ इदानीं यजन्तरूपं यजन्तरूपं धातुः पिश् पेशयति पेषयति, पिश् प्लस् निश् पेशी पेशे पेशय पेशयति प्रेषयति इति रूपम्। लिम्पति नमां लिम्पन्ति कर्माणि, लिम्पन्ति इति अस्ति गीतायां। यजन्तरूपं लिम्पयति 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 कृपया पश्यतु, धातु न तु लिम्पयति, धातु अस्ति चिन्तयामि इति लिम्पयति, लिपि लिप् धातु, धातुः लिप् एव। तुदादिगण धातुः शमादीनाम् अष्टां शनि इति सूत्रेण नुं भवति। धातु न तु इति धातुः, धातुः तु लिप् एव, किन्तु शमादि अष्टानां न तु शमादि शेमुचादीनां इति सूत्रेण, शेमुचादीनां सूत्रं 7158 नुं प्रकरणे वर्तते, तेन नुं भवति। शित् प्रत्यये परे तुदादिगणधातुः, अतः शिति परे नुं भवति। नुम् अत्र भवति नुम्, अनन्तरम् अनुस्वारः भवति, अनुस्वारस्य परसवर्णः लिम्पति इति रूपम्। अतः धातुः लिप् एव, तस्य रूपं कथं लिम्पयति भवति गणेश महोदय? यदि धातुः औपदेशिक रूपं लिम्प् चेत् लिम्पयति, किन्तु अत्र लिप् एव धातु रूपं, न तु लिम्प्। अत्र नुं तु शेमुषादीनां सूत्रेण भवति, न तु धातु इति धातुत्वात्। धातुः न इति धातुः, लिप् एव धातुः। लिप पदयः इति धातुः। लेप्यति लेपयति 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 लिम्पति लेपयति लेपयति। नमां लिम्पन्ति कर्माणि, न मे कर्म फले स्पृहा।
गीतायाम् अस्ति किल हाँ, टु स्टेन् लेपयति लेपनम् अप्लैङ्ग् क्रीम् आल्सो लेपनं लोशन् लेपयति सीव्यति कुत्र वर्तते सीव्यति इति रूपं दिवादि दिवादिगणे धातु सीव् धातु सीव्ति सीव् न तु सीव् क्षम्यतां शिव शिव् शिव् धातुः शिव धात्वादेशः सः अनन्तरं यथा दिव् धातुः दीव्यति भवति तद्वत् अत्र एकं सीव्यति कथं सीव्यति अलिच अली च उत्तमम् अर्वोः रूपदायाः दीर्घः इकः अलिच इति सूत्रेण कुत्र वर्तते अष्टाध्याये द्वितीयपादे 8277 चिन्तयामि इति तत्र ऋभोः रूपदायाः दीर्घः इकः रेपः अथवा वकारः वकारात् परः हलि हल् वर्णः अस्ति चेत् अस्ति पूर्वः इकः स्थाने दीर्घादेशः भवति तः सीव्यति इति रूपं दीव्यति सीव्यति इति दशमगणे वर्तते अतः सिव् इति धातुः तस्य निजन्तरूपं सेवयति सेव् सेवयति सेवयति अथवा चिन्तयतु चिन्तयतु सिव् रूपं नेपदे अपि सेवयति सेवयति सिव् धातोः रूपं सेवयति सेवयति एव चिन्तयामि किन्तु सिव् प्लस् निच् कृत्वा सेवयति एव सेवयति अत्र निच् इति इकारः न तु अलि यदि अल् वर्णः अस्ति तर्हि दीर्घत्वं भवति अत्र न तु अत्र अल् वर्णः अतः सेवयति एव रूपं सेवयति धरति दृधातोः रूपं निजन्तरूपं धारयति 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 इदानीं वदतु महोदय अद्य पाठः उत्साहः अस्ति वा अद्य पाठे आम् आम् उत्साहः अस्ति इति निजन्तप्रयोगानां विषये बहवः दातः सन्ति तस्मिन् विषये विस्तारेण पश्यामः अनन्तरम् इदानीं पाठं पठामः अद्य पाठान् पठितुं मम उत्साहः नास्ति आम् सो लङ् लकारे अद्य पाठान् पठितुं मम उत्साहः नासीत् न आसीत् आसीत् लोट् लकारे अद्य पाठान् पठितुं मम उत्साहः नास्तु नास्तु लिङ् लकारे न स्यात् भवति स्यात् न स्यात् और कर्मणि रूपेण परिवर्तनं भूयते भवति अभूयते अद्य पाठान् पठितुं अद्य पाठैः पठितुं न तत्तु पाठः एव तत् पाठ इति तत्तु कर्म भवति पठनक्रियायाः तस्य परिवर्तनं न करणीयं पाठान् पठितुम् अद्य पाठान् पठितुं मम उत्साहेन भूयते उत्साहेन भूयते उत्साहः इति प्रथमा विभक्तिः तदेव कर्ता सब्जेक्ट् भवति किल उत्साहेन तस्य तृतीया विभक्ति भावे प्रयोगे सो मम परिवर्तनमस्ति न मया न मम इति षष्ठी भवति किल तस्य कथं भवति परिवर्तनं नास्ति न परिवर्तनं न भवति कथं भवति षष्ठी विभक्त्यन्तं पदं न तु कर्ता
उत्साह एव कर्ता हाँ, कस्य उत्साहः मम उत्साहः नास्ति मम उत्साहः नास्ति मम उत्साहेन न भूयते हम्म? अभूयत् अभूयत इति रूपाणि लङ् लकारे अभूयत रूप अस्ति अभूयत अभूयत लोट् लकारे भूयतु अभूयतु न तु अभूयत अभूयतु अभू- कर्मणि हाँ, रूपं कर्मणि वदति अस्ति। किल तु कथं भवति आम् भूयताम् भूयताम् और लिङ् लकारे हम्म, भूयेत भूयेत् भूयेत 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 इति रूपम् आम् क्षम्यतां जी वदतु। कर्मणि प्रयोगे पाठान् पठितुम् अद्य अहम् उत्साहेन न भूयते इति सम्यक् वा मम इत्यत्र अहम् इति प्रयोगः न न करणीयम्। भवति न कथं न भवति यदि अत्र अहम् इति अहं भवति पश्यतु अहम् इति प्रथमा विभक्तिरूपम् अस्मत् शब्दस्य प्रयोगः क्रियते किल तस् अहं क्रियापदं कथं भूयते भवति अहं करोमि अहं पठामि अहम् अस्मि एव अहं भूयते भवति वा अत्र कर्ता नास्ति वा अहं कथं भवति अहं कर्ता यदि भवति अहम् शब्दः भवत्या अहं शब्दः उक्तः अस्ति तर्हि अहं कर्ता भवति अहं भूयते कथं भवति अहमिति प्रथमा विभक्तिः अहमिति प्रथमा विभक्तिः भवति पाठान् पठितुम् अद्य मम उत्साहेन न भूयते वा वदतु पाठान् पठितुम् अद्य मम उत्साहेन न भूयते इति उत्साहेन न मम उत्साह पश्यतु वर्धजी अहं वाक्ये यदा कर्मणि वाक्यपरिवर्तनं करोति वाक्ये यः कर्ता तस्य तृतीया विभक्तिः अत्र पश्य कः कर्ता वाक्ये उत्साहः एव कर्ता न तु मम मम इति षष्ट्यन्तं पदं न तु कर्ता कर्तरि षष्ठी भवति किन्तु वाक्ये न तु तस्य षष्ठी अस्ति किल तो मम इति अत्र न तु कर्ता अतः कथं तस्य परिवर्तनं कर्तुं शक्यते न परिवर्तनं न करणीयं परिवर्तनं न करणीयं कर्म अस्ति चेत् तस्य प्रथमा विभक्तिः कर्ता अस्ति चेत् तस्य तृतीया विभक्तिः कर्ता नास्ति किमर्थं नास्ति अस्ति इति अकर्मक अस्ति उत्साहः अस्ति कर्म नास्ति अस्धातुः अकर्मक धातुः अतः उत्साहः अस्ति उत्साहः एव कर्ता अतः भावे प्रयोगे एव भवति भावे प्रयोगे उत्साहेन न भूयते कस्य मम एव न तु अहं कस्य उत्साह प्रश्नं पृष्ट्वा कस्य उत्साहः न भूयते मम उत्साहः न भूयते कर्तरि वा कर्मणि वा कस्य उत्साहः अस्ति नास्ति मम उत्साहः नास्ति कस्य उत्साहेन न भूयते मम उत्साहेन न भूयते एव मम उत्साहेन ओके पाठान् पठितुम् अद्य मम उत्साहेन न भूयते सम्यक् अन्य धातुं अन्य क्रियापदं प्रयुज्य यदि अकर्मक न तु अकर्मक उत्साहः अस्ति यदि धातुः उत्साह इति अर्थे अस्ति वा उत्साहे कः धातुः अस्ति उत्साहार्थे उत्साह मम enthusiasm हर्ष हर्षति मम उत्साह उत्साहेन प्रश्नं पृच्छति न चिन्तया अन्य क्रियापदं प्रयुज्य उत्साह enthusiasm
उत्साहति उत्साहति अस्ति न तत् उत्साहे enthusiasm interest ut plus ghai pratyaya is there. Utsaha. Utsaha, yeah, that is Utsaha. Anyway, I'm just thinking any other Kriya Padam can use Utsaha. Fine, okay. Okay. Utsagah asti utsagena na bhuyate eva. Mama tattu mama eva. Tadrupam agamiti atau mayati na bhavati. Josha, we can say. In Hindi we have that. Josha. का अर्थः जोश? Enthusiasm. तस्य रूपं जोषति. कस्मिन् गणे वर्तते जोषति? उत्साहः उत्साहः वर्धते इति अकर्मक एव भावे प्रयोगे एव अन्य क्रियापदं प्रयुज्य चिन्तयामि. Anyway, no problem. Okay. So lang lakare abhuyata bas. न तो आभूयत. कथम आभूयत? आ इति उपसर्ग अस्ति चेत् भवति. अत्र अस्ति एव अस्ति नासीत् भवति अभूयत. न आसीत् नासीत् भवति. तत्र कर्मणि रूपेण अभूयत आभूयत भवति न भवति. नाभूयत न प्लस अभूयत न भूयत. कथम आभूयत भवति? न भवति. लङ्लकारे आट् आगमः भवति, अतः आसीत् इति रूपम्. लङ्लकारे किन्तु कर्मणि प्रयोगे तत्र यदा आदधातुके प्रत्यये परे अस्धातोः स्थाने भू इति रूपं भवति. भू इति आदेशः. यदा भू आगमः आदेशरूपेण भवति तत्र सः न तु अजन्त धातुः, अतः आट् आगमः न भवति किल. आट् आगमः भवति वा? आट् आगमः कदा भवति? यदि धातुः अजादिः भवति. अजादि धातु नामेव आट् आगमः. हलादीनां न भवति. अतः अभूयत एव, न तु आभूयत. अस् प्लस यक् प्लस त, अस् प्लस यक् प्लस त, तत्र अस् इति धातोः स्थाने अटम इति चिन्तनीयम्. पश्यतु, अस् धातोः कर्मणि रूपम्, अस् धातोः कर्मणि रूपम्. कर्तरि रूपं भवति अस् प्लस शप् प्लस तिप्. अत्र शप् किं भवति? तस्य लुक् भवति, अतः अस्ति इति रूपम्. अस्ति स्तः सन्ति. कर्मणि अस् प्लस तद्वदेव अस् प्लस लङ्लकारे अस् प्लस तिप् तकार. अत्र धातुः अजादि धातुः, अतः आट् आगमः भवति. आट् आगमं कृत्वा आ प्लस आ अनन्तरं किञ्चित् परिवर्तनं भवति. सकारस्य अत्र ईत् आदेशः अपि भवति. आसीत् इति रूपं. शपः लुक् भवति, आसीत् इति रूपम्. इदानीं कर्मणि अत्र अस् प्लस यक् प्लस त आदधातुके प्रत्यये परे अस् धातोः रूप स्थाने भू आदेशः भवति. भू आदेशं कृत्वा पूर्वं यः धातुः अजादिः अभवत्, इदानीम् अलादिः. अतः आट् आगमः न भवति, अट् एव भवति. अट् आगमं कृत्वा अभूयत एव रूपम्. किल महोदय? परन्तु निषेध रूपेण
न भूयते नाभूयते भवति, न तु आभूयत। हा न भूयत, न अभूयत, न अभूयत, तस्य मम प्रश्न भवतः समासः कृतः अस्ति, न कथं समासः भवति? समासः तु सुप् सुपा समासः, सुप् सुपेन सुबन्तं सुबन्तेन एव समास्यते, न तु तिङन्तेन किल। अत्र अभूयते इति तिङन्तं पदं कथं समासः भवति? यथा आभूयत न भवति, न आमयम् अनामयम् अनामयम्, तद्वदेव भवता अत्र क्रियतं न भवति। नामयम् अनामयम् समासः। न भूयत अनाभूयत आभूयत, न अनाभूयत न भवति। न करणीयम्। न अभूयत, न केवलं सन्धिः एव, नाभूयत। अवगच्छन्ति वा? देन् लङ् लकारे न भूतवान् इति तवतु प्रत्यये सम्यक् न भूत, उत्साहः न भूतवान् मम, उत्साहः मम न भूतः अपि वक्तुं शक्यते। अकर्मकधातुत्वात्, अकर्मकत्वात् धातोः नजन्त तारूपमपि प्रयुज्य वक्तुं शक्यते। न भूतः इति कर्तरि एव, कर्मणि अपि भूतः, कर्तरि अपि भूतः। कर्मणि कर्तरि उत्साहः न भूतः अथवा न भूतवान्। कर्मणि उत्साहेन न भूतं भवति, उत्साहेन न भूतं किल। अकर्मक अस्ति अतः भूतं। पुनः एकम् अभ्यासं कुर्मः। पश्यतु अत्र अहं किञ्चित् पदं लिखामि, तस्य तदनुसारं कोऽपि क्रियापदं वदतु। यथा आरः, आरः इत्युक्ते किं? माला। आरः इत्युक्ते माला, नेक्लेस् किल। धातुः अस्ति, धातोः कः धातुः इति वक्तुं शक्यते, तस्य क्रिया तिङन्तं रूपं वदतु। अन्यन्तं वा न्यन्तं वा कोऽपि। आरः हृ धातोः रूपम् अरति अथवा हारयति इति एतावत् वक्तुं शक्यते किल। हरति हारयति, हृ धातोः रूपमेव, हृ प्लस् घञ् चिन्तयामि, हारः कण्ठाहारः नेक्लेस् भवति किल। तद्वत् एव उपहारः, उपहारः इत्युक्ते किम्? उपहारः प्रेसेंट हेल्प। क्रियापदं वदतु। उपहरति, सिंपल। उपहारः प्रेसेंट, उपहरति ई प्रेसेंस। तद्वदेव हरणं, हरणम् इत्युक्ते किम्? टेक अवे, टेकिंग हरणं। चोरः हरति हरणं। क्रियारूपं तिङन्तरूपम् अपहरति, अपहरति, हरति एव, हरति अपहरति इति, हरति अपहरति। यथा हारं हरति अपहरति, तद्वत्। परिहासः, परिहासः इति किम्? लाफिंग जोक, जोक परिहासः, हास्यं परिहासः। परिहासः असति अथवा परिहसति, आशयति, लिसनिंग टू द जोक, जोक मेक्स पीपल लाफ, राइट। हासयति, हसति हासयति, तिङन्तरूपम्, हसति हासयति। स्पर्शः, स्पृशति, स्पृशति स्पर्शयति, cause to touch, स्पर्शः इति। जन स्नेहः, स्निग्धः, स्निह्यति,
स्निग्ध्यति स्निग्ध्यति धातुः स्निग्ध्यति अतः स्नेहयति अपि अस्ति निजन्तरूपं स्नेहयति कास् टु लव् स्थापनं स्थापनं स्थापयति स्थापयति तिष्ठति स्थापयति तिष्ठति अथवा स्थापयति संवरणम् इत्युक्ते किं क्लोसिंग संवरणं क्लोसिंग संवरति आपणिकः आपणिकः संवरति क्लोसेस् वर्ड् आपणं संवरति क्लोसिंग संवरति बृधातोः रूपं स्मारकः स्मारकः इस् स्मरति स्मारकः रिमैंडर् मया प्रति कक्षां पूर्वं वाट्सप् मध्ये स्मारक सन्देशः मया प्रति कक्षां पूर्वे प्रेष्यते किल स्मारकः रिमैंडर् कासिंग टू रिमाइंड क्रिया रूपं स्मारयति विस्मृतिः इत्युक्ते फॉरगेटफुलनेस विस्मृति स्मृतिः स्मरति स्मर्यते इति स्मृतिः स्मरति कासुटिव निजन्तरूपं स्मारयति सूचना इत्युक्ते किम् नोटिस इन्फॉर्मेशन किल मया सूचना दत्ता अद्य कक्षा अस्ति इति पूर्वं सूचना मेसेज सूचना इन्फॉर्मेशन सूचयति सूचना क्रियायाः सूचकः सूचयति तद्वत् एव सज्जा इत्युक्ते किम् get ready सज्जा इति डेकोरेशन आल्सो अलंकार that meaning also अलंकारे अर्थे अपि वर्तते गेट रेडी सज्जते डेकोरेशन आल्सो इज दैट he decorates the house सः गृहस्य किं करोति गृहं सज्जायति धातु षञ्ज् भवति धातु उपदायामपि हल् वर्णः एव अतः सज्जयति एव रूपं भवति षञ्ज् इति धातोः रूपं सज्जयति इति श्रावकः कः अर्थः श्रावकः listening न श्रावकः इत्युक्ते किं कः अर्थः speaker right speaker Shavaka is the one who causes you to listen. It means what? The speaker, right? The narrator narrates. Shravayati. Shravayati. He causes you to listen. He speaks and you hear. He makes you hear. Means makes you Shravayati. Shrunoti Shravayati. Ears cause to hear. Shravakaha Shravayati. सज्जकः सज्जयति सूचकः सूचयति धातु स्मारकः स्मरति अथवा स्मारयति इति Smaraka also means monument. Monument is Smaraka also means we remember possibly yes reminder monument. Therefore it remains of something Smaraka yes monument it's also yes possible yes all these are extension Shravanam Shrunoti अथवा Shrunoti Shravayati iti निजन्तरूपम् मया पृष्टः मम प्रश्नम् एतत्
श्रु अथवा श्रु द्वयोः कः श्रु वा श्रु वा शृणोति धातु अस्ति शृणोति श्रु श्रु किल न संस्कृतं धातुः श्रु धातुः एव किल धातुः श्रु धातुः धातुः औपदेशिक धातुः तु श्रु एव किन्तु यदा गणविकरणः भवति विकल्पेन गणविकरणः यद्यपि धातुः प्रथमगणे एव वर्तते भ्वादिगणे तथापि श्नु इति पञ्चमगणविकरणः भवति सार्वधातुके प्रत्यये परे तत्र यदा श्नु भवति तत्र श्रु धातोः रूपमपि परिवर्तनं भवति तत्र श्रु धातोः स्थाने स्थाने श्रु भवति आदेशः अतः श्रु प्लस नु प्लस ति शृणोति इति रूपं न तु शृणोति अशुद्ध रूपं शृणोति एव शुद्ध रूपं कृदन्त रूपे कृदन्तत्रपि श्रु एव भवति यथा श्रु प्लस त श्रुत श्रुतं श्रुतवान् इति रूपं किल अतः सार्वधातुके श्रु इति एवं रूपं दृश्यते आदधातुके आदधातुक कृदन्तः वा कृदन्त रूपे कृदन्त रूपाणि आदधातुके अथवा सन्नन्त कोऽपि भवतु तत्र श्रु एव दृश्यते श्रु तदेव औपदेशिक धातुः श्रु श्रवणे इति अर्थः श्रु प्लस श्रुतः श्रुतवान् इति रूपाणि किन्तु सार्वधातुके शृणोति शृणोत् शृणुयात् इति रूपम् अवगच्छन्ति वा श्रूयते इति कर्मणि तत्तु सार्वधातुक श्रु प्लस यक् प्लस ते श्रूयते इति रूपम् किल आम् महोदय इदानीं पुनः पाठम् चतुर्विंशतितमवाक्यं गृहस्वामी दास् सम्प्रेष्य गृहं प्रत्यागतवान् गृहं प्रति आगतवान् किल गृहस्वामी इति समासः गृहस्य स्वामी षष्ठी तत्पुरुषसमासः किं प्रातिपदिकं गृहस्वामिन् नकार गृहस्वामिन् इति नकारान्त स्वामी स्वामिनो स्वामिनः मास्टर् ऑफ द हाउस डैश सम्प्रेष्य बान्धवान् बान्धवान् सम्प्रेष्य having sent them प्रेष्य वदतु प्रेष्य कुत्र वदति कस्मिन् गणे प्रेष्य सम्प्रेष्य प्रेषयति इति रूपमस्ति किल सेन्स् टेन्त् गणः सम्पूर्वक प्रेष्य अस्ति किल कुत्र भवति दशमगणे वा प्रेषयति इति रूपमस्ति प्रेषयति वदतु भुवादिगणे अस्ति भुवादिगणे कथं भुवादिगणे भवति प्रेष अस्ति प्रेष तथा तु प्रेषते एव रूपं भवति किल आत्मनेपदी दिवादिगणं भवति तर्हि प्रेष्यते प्रेष्यति इति रूपं भवति न प्रेष पश्यतु दिवादिगणे यदि भवति तत्र अलन्त धातूनां संयोगरूपेण वर्तते यथा प्रेष्य यथा दीव्य पश्यतु दीव्य अत्र संयुक्तरूपेण संयुक्तव्यञ्जनानि भवति यकारात् पूर्वं व्यञ्जनं भवति यकारात् पूर्वं किम् अस्ति स्वरः अस्ति स्वरवर्णः अस्ति कथं दिवादिगणः भवति न प्रेषयति वदतु कस्य गणस्य गणधातुः प्रेष इति भवादिगणस्य धातु प्रेष इति द्वादिगणे वर्तते किन्तु तत्र तु प्रेषते इव रूपं भवति प्रेषते
प्रेष आम् गतौ इत्यर्थे प्रेषते प्रेषयते प्रेषन्ते कथं प्रेषयति भवति यदि निजन्त निजन्तरूपमपि न भवति प्रेष प्लस निच् प्रेषि भवति प्रेषि तत्र प्रेषयति प्रेषि प्रेष निजन्तरूपम् निजन्तरूपं प्रेषयति भवति प्रेषयति अथवा चिन्तयामि प्रेषयति इति रूपं प्रेष निजन्त प्रेषिति निजन्त भ्वादिगणस्य निजन्त रूपं प्रेषयति किन्तु आत्मनेपदी धातुः अतः प्रेषयति प्रेषयते तत्र अभिप्राय क्रियापले प्रेषयते परगामी क्रियापले प्रेषयति इति रूपं किन्तु अहं चिन्तयामि इष् इति क्षम्यताम्। धातुः अस्ति इष् गतौ इति प्रपूर्वक इष् धातु न भवति इष् धातुः सम्यक् गतौ गतौ टु गो प्रापूर्वक उपसर्गेण धात्वर्थः अन्यत्र नीयते प्रापूर्वक इष् प्लस प्रापूर्वक इष् प्रेष भवति एतावदपि भवितुम् अर्हति मम चिन्तनमेव एतावदेव अस्ति प्रेष प्रा प्लस इष् प्रेष प्रापूर्वक इष् धातुः अनन्तरं तस्य निजन्तरूपं प्रेष यथा अत्र तद्वत् प्रेष इति धातोः निजन्तरूपं प्रेषयति तद्वत् प्रापूर्वक इष् धातुः इषु इति धातुः अपि अस्ति इच्छायाम् अर्थे भ्वादिगणे इष् इति धातुः अपि अस्ति कुत्र भ्वादिगणे एव गतौ अर्थे गत्यर्थक धातुः गत्यर्थक धातुः इषु इच्छायाम् इष् इष गतौ प्रापूर्वक इष् धातोः निजन्तरूपं प्रेषयति अथवा प्रेष धातोः रूपमपि प्रेषयति एव तदेव अत्र प्रेषयति सम्प्रेक्ष्य अत्र सम्प्रेष्य अथवा सम्पूर्वक प्रापूर्वक इष् धातुः प्लस ल्यप् प्रत्ययः सम्प्रेष्य अतः सम्प्रेषयति रूपं पाठे किम् उक्तमस्ति सम्प्रेष्य सम्प्रेष्य प्रेष्य यदि इष् धातुः वा अथवा प्रेष धातुः भ्वादिगण वक्तुं शक्यते सम्प्रेष्य having sent cost to send प्रेष धातुः अपि भवितुम् अर्हति भ्वादिगण धातुः अथवा इष् धातुः भ्वादिगण धातुः गतौ गत्यर्थक धातुः गृहस्वामी सम्प्रेष्य बान्धवान् सम्प्रेष्य गृहं प्रति आगतवान् आगच्छति अथवा आगच्छत् आगच्छतु आगच्छेत् इति रूपं कर्मणि किन्तु प्रति इत्यस्य प्रयोगं करणीयं न प्रत्यागच्छत् तत्तु गृहम् आगतवान् गृहं प्रति आगतवान् इति goes towards the house he came back to home isn't came it back home गृहं प्रति इति अत्र प्रयुज्य गृहपदस्य गृहशब्दस्य द्वितीया विभक्तिः उपपदविभक्तिः भवति गृहं प्रति यदि गमनक्रियायाः यदि वयं जानीमः गमनक्रिया यत्र प्रयुज्यते तत्र किम् उद्देश्य किं स्थानम् उद्देश्य गमनक्रियां करोति तत् कर्मरूपेण वर्तते यथा रामः वनं गच्छति कुत्र गच्छति वनं तदेव तद् उद्देश्य एव गमनं करोति रामः किल अतः वनं कर्म भवति अतः द्वितीया विभक्ति प्रति अपि प्रयुज्य वक्तुं शक्यते तत्र प्रति भवति वा न भवतु तेन किमपि परिवर्तनं न भवति प्रति प्रयुज्य तत्र उपपदमस्ति तेन गृहशब्दस्य द्वितीया विभक्तिः भवति गृहं प्रति किन्तु अर्थे किञ्चित् चिन्तयामि भिन्नार्थः अस्ति गृहं प्रति इत्युक्ते टुवर्ड्स् दि हौस् गृहम् आगतवान् इत्युक्ते he comes back to the house
यथा पर्वतं प्रति गच्छति, पर्वतं प्रति गच्छति, न तु पर्वतं गच्छति. He goes towards the mountain. रामः वनं प्रति गच्छति. He goes towards the forest. Does he go to the forest? Vanam gachati directly it says. There it's very clearly says he goes to the forest. Into vanam prati means not it goes to not to the forest, it goes towards the forest. Their uddeshya is different. So tatra vaktuhu ichchanusaram यदि वक्ता किं वक्तुम् इच्छति, वनं गच्छति वा अथवा वनं प्रति गच्छति इति वक्तुम् इच्छति, तदनुसारं भवति. प्रति प्रयुज्य उपपद विभक्तिः भवति. प्रतिं विना तत्र कर्म एव भवति, तत्र द्वितीया विभक्तिः. Yeah, we can say like Ramaha Vanam Gachati means definitely he'll go to Vanam. Ramaha Vanam Prati Gachati means he will start towards Vanam, but he may go to other some He will goes towards the forest. forest. Towards the forest, the direction of the forest. Where the forest is towards the forest. But does he go to the forest? You cannot say. Okay. And अत्र when प्रतिपूर्वक आगतवान्, प्रत्यागतवान् अत्र क्रियापदेन सह भवति. अतः प्रत्यागतवान् returns. So you don't have to split like that. So गृहं प्रत्यागतवान्, प्रतिपूर्वक आगत. Therefore it comes back home only. Here it is we can take प्रत्यागतवान् प्रति उपसर्गः, प्रति आ इति उपसर्गाः उपसर्गौ स्तः तत्र क्रियापदेन. अतः गृहम् इति कर्म एव. गृहं प्रत्यागतवान्. so we can use Prati as Upasarga, and also otherwise we can use it as the Upapada Vibhakti. अत्र कथं प्रयुज्यते इति तु निर्णयं भवत्याः इच्छा एव. गृहम् इति सन्धिं विच्छेदं कृत्वा गृहं प्रति आगतवान् अथवा गृहं प्रत्यागतवान्. प्रति इति अत्र उपसर्गम् इति मत्वा क्रियापदेन सह प्रयुज्यते. तत्र गृहं कर्मपदं भवति. प्रति इति उपपदरूपेण प्रयुज्यते. तत्र गृहं प्रति क्रियापदमस्ति आगतवान्. There he comes towards the house. Meaning is different. The slight difference is there in the meaning. He comes, returns, he comes towards his house. Does he go to his house? We cannot say. But griham pratyagatavan, when you say pratyaya as upasarga, there it is very clear. He comes back home. He came back home. So in other lakaras, can we say like this? Lat lakara, if we take pratyagachat, pratyagachat. No, sorry. Pratyagachateva. So taking prati and a as upasarga to the gam dhatu. Then pratyagachat. If lat lakara means that is okay, lang lakara. Pratyagachati. Prati plus agachati, pratyagachati. Oh, we have to take a only there. Yeah, because a is there. Prati purvaka, not prati gachati. Agachati, pratyagachati. Prati plus a, two upasargas are there. Okay. So if we take lat lakara, prati gachati. If we take lang lakara, prati plus agachat, pratyagachat. Meaning itself, pratyagachati is No, the no. meaning. Prati plus a is the upasarga. That you cannot change. Prati plus dvau upasargau asti atra. Prati plus a ang. Okay. Gam dhatoho kriyapadam rupam gacchati agacchati pratyagacchati. This is one. Similarly, pratyagachat, pratyagachet, pratyagachatu eva rupam. Prati agachat means returns. Pratyagachati also same meaning.
Pratyagachati also doesn't change the meaning of this agachati returns, pratyagachati. See, agachati goes, agachati comes back. That comes. Pratigachati which returns. I mean, what is the difference? Returns and comes back. If any difference is there, then it is, returns back. Returns back, that is the meaning. If prati is it's taken as upasarga, then it is the kriyapadam. Then the griha will be karma. If prati is not taken as upasarga, it is used separately as upapada. Then also the karma griha will be in dvitiya, because this as upapada will govern karma. That the meaning is different. He comes towards his home, not his home. We cannot say. So he going and coming towards his home. Whereas as upasarga, if you take to the dhatu, there it is very clearly said, he comes back home, returned back home. Pratyagachat. Understand? Yeah, here he returns home only. We have to take. He returns home, yes. Returned Bandhavam home. sampreshya Yeah. graham prati Pratyagatavan. agatavan. Okay. Pratyagatavan, yes, returned home. Simple, this is okay. Dash patrikaha patitum saha grantalayam gatavan. Patrikaha patitum eva. Patrika Srilinga. Patrikaha patitum saha grantalayam gatavan. Saha grantalayam gacchati agacchatu gacchatu gachet karmani stena gamyate. Kutra granta layaha. Patrikaha patitum, that will be as it is. तस्य परिवर्तनं न भवति कर्मणि कर्मणि वा कर्तरि वा पत्रिकाः पठितुं तेन ग्रन्थालयः गतः तेन ग्रन्थालयः गतः इति कर्मणि गम्यते तेन गम्यते ग्रन्थालयः गम्यते अगम्यत गम्यतां गम्येत इति रूपाणि किल yes Is it not Patrikanaji? पत्रिका श्रीलिंगा पत्रिका पत्रिके पत्रिकाः पत्रिकां पत्रिके पत्रिकाः Okay. पत्रिका इति श्रीलिंग पत्रिका इति पुल्लिंगे न वर्तते But 1 minute. In that sentence, the gatavan is tavatu pratyaya. So gataha also we can write patitum saha grantalayam gataha ta prati. Yes. Saha grantalayam gataha. Yes. And then in karmani also. Tena grantalayah gataha. Because grantalayah pullinge vartate karma asti karmanusaram gataha eva. Okay. In karmani prayoga tavatu pratyayasya prayogam na karaniyam na? Na bhavati. Tavatu kartari bhute kartari. Okay. Bhute karmani tha pratyaya. Okay. Astu. Kshamyatam Sharanji, coming back to Pratyagata. In Lang Lakare, what is it? Is it Pratyagamishyat? Pratyagachyate. Not gamishyate. Gamishyate katham bhavati. Lit lakar bhavishyati. Prati plus a plus gam plus lang lakara, gam plus shap plus takara, gam iti tasya tasane gach adesha bhavati. Gach plus shap gacha agachat prati pasargaha yam sandhim kurtva pratyagachat. So Lang Lakare Pratyagachat. Pratyagachat is equal to pratyagatavan. Kila pratyagatavan. Atra अन्यम् अभ्यासम् अपि कुर्मः. गम् धातुः औपदेशिकरूपं गम्लु गतौ किल कुत्र वर्तते कस्मिन् गणे भवादिः धातुः परस्मैपदी सकर्मकः वा अकर्मकः वदतु. न तु अकर्मक सकर्मक. रामः वनं गच्छति. वनम् इति वनं कर्म भवति किल सकर्मकः एव.
सेट् वा अनिट् वा वेब्सैट् दृष्ट्वा वदतु सेट् वा अनिट् वा Jigamishati, we can tell, no? So, गतः यदि सेट् भवति तर्हि कथं गतः भवति गमितवान् भवति गमितः भवति अनिट् एव धातुः अनिट् धातुः तत् स्मरणीयम् किन्तु गमिष्यति भवति कथं गमिष्यति परस्मैपदेषु गमेः इट् भवति okay. परस्मैपदप्रत्यये परे तत्र इट् आगमः भवति किन्तु धातुः अनिट् एव जिगमिषति तत्र जिगमिषति इति परस्मैपदप्रत्ययः प्रयुज्यते अतः सेट् भवति ओके गमेः गिट् परस्मैपदेषु इति सूत्रम् अस्ति तदपि दृष्टमेव चिन्ता नास्ति कठिनं स्मरणीयं कठिनं गमेः गिट् इति सूत्रमस्ति Gamerit. गमेरेट् परस्मैपदेषु सूत्रम् इदानीं गम् धातोः इदानीमेव दृष्टं लङ् रूपं लट् रूपं गच्छति लङ् रूपम् अगच्छत् लोट् रूपं गच्छतु लिङ् रूपं गच्छेत् सार्वधातुक रूपाणि कर्तरि वा कर्मणि वा Kartari. कर्तरि Okay. गम् कर्तरि कर्मणि Gacchati. Agam. गम्यते Gamyata. Gamyate. गम्यते गम्यताम् अगम्येत अगम्यत गम्यताम् Gamyatam. Gamyet. गम्येत Gamyeta. गम्येत गम् धातु इदानीं गम् धातोः गम् एव एतत्तु ल कर्तरि सार्वधातुक ल कर्मणि इदानीं रूपं वदतु गम् प्लस् त फलादि आदधातुक प्रत्यय हिट् भवति वा न भवति किमर्थं न भवति अनिट्वात् हिट् न भवति अतः रूपं गम् प्लस् त गन्तः मकारस्य किं भवति मकारस्य लोपः भवति लोपं गतः एव यथा नम् नतः रम् रतः गमपि गतः एव तदपि दृष्टं कुत्र अस्ति सूत्रं केन सूत्रेण भवति अनुदात्त सूत्रमस्ति किल 63 चिन्तयामि 63 64 30 न तु 37 गतः इति रूपं तव तु रूपं गतवान् Gatavan. तव तु इति तत्र रूपं भवति गम् प्लस् तव तु अत्रापि गत गतवत् एव गत इति एव किन्तु पुल्लिङ्गे गतः गतो गतः स्त्रीलिङ्गे पुल्लिङ्गे गतः गतो गताः इति रूपं स्त्रीलिङ्गे गत इति प्रातिपदिकं टाप् प्रत्ययं योजयित्वा गता गता गते गते Gataha. नपुंसकलिङ्गे Gatam. Gate. गतं Gatani. गतं गते गते गतानि इति रूपं किल गतवत् प्रातिपदिकं पुल्लिङ्गे गतवान् गतवन्तौ गतवन्तः Gatavantaha. गतवान् गतवन्तौ गतवन्तौ गतवन्तः गतवन्तः पुल्लिङ्गे स्त्रीलिङ्गे गतवती Gatavatya. गतवत्यौ Gatavatyaha. गतवती गतवत्यौ गतवत्यः गतवत्यः नपुंसकलिङ्गे वदतु Jagat. जगत् जगति Jagati. जगन्ति शब्दवत् गतवत् Gatavati. भवति गतवती अत्र वयं जानीमः इ इति शी प्रत्ययः औङ्गः शी किल रिमेम्बर् Yes. औ and out will be replaced by she सर्वनामस्थाने प्रत्यये परे नुम् भवति उपधायाः दीर्घत्वं गतवन्ती रैट्
November. Here, Gatavati, Shashoho Shihi. sorry, not Dirgha. Sorry, Kshamyatam. Not the Dirgha. Gatavati, Gatavati, Gatavati. Not Dirgha. Jagat, Jagati, Jaganti. Jaganti. Not Dirgha. I said by mistake. Sorry. Yeah, no, here Upadadi will not up. Just Num will come. That's it. Tavatu. Then Trich Pratyaya. Trich Pratyaya Rupam. Gatavatra, Gatav. Gam plus Trich. Gantru. Gantra. अत्र लोपः न भवति यदि कित् प्रत्ययः भवति तर्हि अनुदातो उपदेशधातूनाम् अनुस्वारस्य लोपः भवति गम प्लस ता प्रत्यय गत किन्तु अत्र न तु कित् प्रत्ययः तेन मकारस्य लोपः न भवति गम प्लस तृ मकारस्य अनुस्वारः भवति पश्चपदान्तस्य जलि अनन्तरम् अनुस्वारस्य इ परस्वरः तेन गन्तृ इति रूपं किल पुल्लिङ्गे Ganta. गकारान्त गन्ता Gantara. गन्ता गन्तारो गन्तारः इति गन्ता गन्तारो गन्तारः गन्तारः श्रीलिङ्गे वदतु ङी प्रत्ययः भवति यथा शत्रु तत्रापि ङी प्रत्यय इ योजयित्वा गन्त्र प्लस इ गन्त्री गन्त्री Gantriyau. गन्त्र्यौ Gantriyah. गन्त्र्यः इति रूपम् श्रीलिङ्गे नपुंसकलिङ्गे दातृ दातृणी दातॄनि क्या गन्त्र Gantru. Gantrini. Gantru. गन्त्र गन्त्रुणी अत्र नी इ गन्त्र. शी औङ्गः शी किल शी सर्वनामस्थाने प्रत्यये परे अत्र दीर्घत्वं भवति गन्त्र गन्त्रुनी गन्त्रूनि Gantruni. नुं भवति कथं नुं भवति नपुंसकस्य जलचः सूत्रेण नुं कृत्वा अनन्तरं सर्वनामस्थाने परे लकारस्य उपधायाः दीर्घत्वं नोपधायाः दीर्घत्वं भवति गन्त्रूनि इति रूपं सर्वं दृष्टं जानीमः एव गन्त्र गन्त्रुणी गन्त्रुणी दातृ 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 इति शब्दमञ्जर्यमेव अस्ति शब्दः तृच् त्यजन् तृच् रूपम् इदानीं तृच् रूपं कृतं नुल् रूपं नुल् इति पश्यतु नुल् इति धातुपाठे समानरूपेण प्रत्ययद्वयमस्ति नुल् इति कर्तरि नुल् भवति कर्तरि नुल् इति तत्र कः अर्थः भवति यः कर्ता यथा पाठकः रीडर् चालकः ड्रैवर् तद्वत् नुल् गम प्लस नुल् वदतु गम प्लस नुल् किं भवति कामक गम प्लस नुल् अत्र कस्मिन् अर्थे नुल् प्रयुज्यते कर्ता कर्तरि यः कारकमपि एतावत् एव तत्रापि गम नित्वात् किं भवति उपधायाः वृद्धिः So gam. गाम गाम प्लस अक गामक पुल्लिङ्गे गामकः गामको गामकः श्रीलिङ्गे Gamaki. गामिका वेरी गुड गामकः दिस इज गामकौ पुल्लिङ्गे गामकौ गामकाः श्रीलिङ्गे प्रत्ययस्थ ककारात् पूर्वः यः अकारः अस्ति तस्य स्थाने इकारः आदेशः भवति प्लीज नोट धातु इज गामक शब्द इज गामक राइट हियर व्हाट इज अका इज द प्रत्यय ड्वल प्रत्यय ककार इज द राइट ककार इज ककारात् पूर्वं किम् अस्ति व्हाट इज दैट akara kakara is this is ending with akara penultimate is kakara this aka is the kakara is a part of the pratyaya kakara puram kim asti akarah yadi
टाप् प्रत्ययः परः भवति तर्हि अकारस्य स्थाने इकारः आदेशः भवति. It's the rule. 7344 we saw. I don't know whether we saw in this class. I told you that, but you can remember or you want to see. Simple one that is not difficult. Simple sutra. I'll show you 7344. You can easily make that all the null into. Pratyastat kat purvasya. Yes, the same. Pratyastat kat purvasya ataha it. Simple sutra. You can see the sutra itself, you can understand. Pratyasta, that which is in the pratyaya. What? Pratyastat, kat means kakarat. Purvasya, ataha is akara. Akara will be replaced by it. When? Api, when it followed by ap. Api means tap, chap, dap. Api is Saptami Bhakti. Asupaha, that is Nanj. So therefore, what will happen? You can see all the examples. Okay, example not given. Example we will see here. So pratyastat kakarat purvasya akarasya ikaraha adesha bhavati tap pratyaya api praye. Here tap pratyaya. Therefore, gam plus ika plus a will become gamika. Like shikshika, adhyapika, karika also. Like that. Understand? Yes. So gamika pratipadikam Srilinga. So tasya gamika then Gamike, Gamikaha. gamika. Napumsakalinge. So it's null is karta. So Napumsakalinga is will come. Generally we don't use that. So leave that out. Okay, null. Null. Anya arte api prayujyate. That also we'll see. Before that. Tuman. Tum will become Tumanantarupam. Gantum. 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 Atra Tumaniti natu kit pratyah. Ataha makarasya lopaha na bhavati. Yata gantra tadvateva gantum iti rupam. Makarasya anuswarasya paraswara gantum. Tuman arte eva. Tuman kasmin arte prayujyate. To Please tell. go. Huh? No. Yeah, to go. But what is technically say? Anyone? Kriyayam, kriyartayam. Remember? Yeah. An action is taken for the purpose of Yata Ramaha Gachati. Kutra Gachati? Vanam gachati. Vanam. Bhojanalayam. Always Vanam. Why are you sitting to Vanam? Bhojanalayam. Bhojanalayam Gachati. Kimattam Gachati? Bhojanartham. Aditum. Kaditum. So, Mukhya Kriya is Kanadara Kriya. Tadartameva Gamanam Karoti. Kaditum Bhojanalayam Gachati. Right? This is what? This is Kriyartha Kriya. Is an action. Mukhya Kriya is Kaditum, Kadana Kriya. Tadartam Kriyam Karoti, Gamana Kriyam Karoti. Kriyam Kriyartayam Sati Tumam Pratyaha Bhavati. That action for Mukhya Kriya, that will take Tum Pratyaya. Kriyayam Kriyartayam Tumam. Okay. Same way, null also can come. The same meaning. Therefore, what will happen? Ramaha Kaditum Kadakaha Bhojanalayam Gachati. This is also valid. Same here. Don't take Kadaka to be Karta. Not that. It's an Avyaya. Kaditum Kadaka is equal to that is a null here. Understand? This is another null. Same form as the Kartari null, but here it is different null. But here you will have only Gamaka only. Okay. Kadakaha, not Avyaya. Yeah. Tuman nulau sutram is there. Kriyayam, kriyartayam, tuman nulau. So the sutra. Tuman nulau kriyayam, kriyartayam. See. Bhavishyati eva in the future. That is action which is to be performed in future. Kriyayam, kriyartayam upapade dhatoho bhavishyati kale future tense. Tuman nulau pratyayo bhavataha eta Bhoktum Brajati. Bhoktum Mukhya Kriya. Tadartam Brajana Kriyam Karoti. Bhojakaha Brajakti also valid. Bhojakaha Brajati.
Understand? Yeah, great. So null. अत किमर्थं नुल् विधीयते यावता नुल् त्वचो इति सामान्येन विहिते एव सः अस्मिन्नपि विषयते भविष्यति नो हियर् इट् इस् क्रियायां क्रियातायाम् एव भवति अतः त्रिजादेः त्रिच् etc will not come here. So that is that note. This is one more form. Okay. This is then next one. Twa, Trish, anything left out? Chatra, okay. Gam dhatu is parasipadi. Therefore, Chatra. Chatranta rupam. गच्छत् गच्छन् Ah. गच्छ So, pullinge gachan, गच्छन्तौ गच्छन्तः गच्छत् gachantau. गच्छन्तः Strilinge, गच्छति no. No, गच्छन्ति 1-4. Gachanti. No, Gachanti 1-4 is is num is a must, and 6 is there is Must. optional. 1-4-10 is a must. 6 num is optional. Therefore, gachanti must be not gachati. Gachanti. Gachanti itself is a pratipadika. You have seen, remember? yes yes yeah Gachanti Yes, 1-4-10 num is a must. The pratipadika. yeah Prastudadigana optional. Gachanti, gachantyau, gachantyah. Napumsakalinge. जगत् गच्छत् गच्छत् Gachat. गच्छति गच्छति गच्छते गच्छन् Gachati. गच्छन्ति गच्छति गच्छन्ति Jagat Shabdavati. Ah. Shanaj Bhavati va. गम्यमाण yes That is Amyate. when Shanaj can be applied. Karmani. Kada. Atmani. Atmani. कर्मणि प्रयोगे कर्मणि Karmani, that is important. Prayoge, Karmani prayoge, Shanaj Bhavati. Right? That is important. Karmani Yeah. Shanaj Bhavati. When we say use Shanaj means it has to be Karmani eva. Kila. Therefore, there the form would be गम्य Gam plus Yak plus Ana. आनन् Ane Muk गम्य Bhavati. मुक् agama will come गम्यमान Gamyamana. गम्यमान So Gamyamanaha Pullinge Gamyamanau. Then माना okay Gamyamanaha. गम्यमानाः Strilinge गम्यमाना Gamyamana. Then Gamya गम्यमाने Ane Gamyamanaha. गम्यमानाः Napumsakalinge Gamyamanam. Gamyamani. गम्यमाने Gamyamanani. गम्यमानानि Many. So Shatru, Shanach, Nul, Tumun, Trich, Tavatu. Okay. Then what about Yat Tritya Pratyaya? Gam. Which one you will use? Yat. Okay. First is Aniya. Become गमनीयं गमनीयं Gamaniya. Can be taken in all the gender. Gamaniya. Then Tavya. गन्तव्य Gantavya. Gantavya. गन्तव्य So Gamaniya, Gantavya. What about Yat or Nyat or Kyap? Which one you will use? Ru aloho Nyat. Ru aloho Nyat. Acho Yat. Remember? Yeah. We have forgotten all those things. It's long back. So upon a time we saw all those things. Acho Yat. Trityaha Acho Yat. Ajadi dhatoho Yat pratyaya bhavati. Haladi अथवा ऋकारस्य अतः Nyat. यत् ण्यत् भवति ण्यत् प्रत्यय राइट Yeah. सो ण्यत् प्रत्यय योजयित्वा रूपं भवति not ण्यत् Gamya. but one sutram another rule is there that gam dhatu has got if you say ganya is a wrong form so not ganya so gam dhatu we have one makara that the last letter is pakara last letter pakara. One sutram is that it becomes gamya only, not this sutram. You have to check the sutra pata. Let me open the sutra pata.
third shot. कृत्याः अधिकारे वर्तते कुत्र अत्र कृत्याः तव्यत्तनीयः नीरः दाचोयत् तकीशसि दन् य सूत्र गम्य we have seen this. Okay, let me what is the sutra? Gam becomes gamya. Katham gamya bhavati. Gamya means gamyaha. Putra, I mean, the prayoga that should be reached. Trityaha. So that means gamaniyam, yata gamaniyam, tadvat. Gamaniyam, gantavyam. Similarly, gamyam. So same meaning. So there. What pratyaya? Poho atupadat. Is that? Yeah, poho atupadat. Yeah, this is the one. Pakara at the end letter. Okay, Gamdhatu, sorry. This is what I was thinking. I was just searching for the sutra. Poho atupada, that is sutra. Pakara, pavarga at the end. Gamdhatu having pavarga preceded by atupada. Therefore, poho atupada. Yadyapi dhatuhu alanta dhatuhu tatapi riraloho nyat sutrena nyat pratyana bhavati kintu poho atupada titi sutrena. This also we have seen long back all those things. Yeah. This. Tena yat pratyah eva bhavati natu nyat. Therefore, gamya eva tirupam, not to gamya. Gamya is ashuddha. Is any word gamya? No. That will not come. Okay. Gamya. Right? Understand? Vanam gamyam. Vanam should be this. Vanam gantavyam. Ramena. Vanam gantavyam. Vanam gamyam. You can see the usage. Right? Okay. Gam dhatu nijanta rupam. Gami. Gami. Then, same thing you can repeat. What will be the lat rupam? All the lakara. Sarvadhatuka lakara. What is that? Laha kartari. Karmani api. So laha kartari will become Gamishyati. no. Nijanta rupam. Not lit lakara. Lat rupam eva. Gami. Gamyati. Doesn't look nice. By gamyati. Nijanta kartari lat rupam. Is it clear? Nijanta kartari. Lat rupam eva. Gami. Gamayati. Gamyati. Gamayati. Gamayati. Katham gamayati bhavati. Gami asti. Right? Gamayati. It's correct only, but you have to tell me how it is. Huh? Gam. Gami plus nich. Nich is ni. Ne pare. Then what will happen? Nehe. Nehe aniti. Yes, dhatu is nege, aniti. Therefore, the dhatu itself is gami, kshamita. Then when you do gami, here I will write gami. Gami is nijanta rupam. Nege, then Shap. shap plus Ti. ti. Then followed by what? Followed by shap. So aniti, nege, aniti, by that sutra, ne will become lopaha. Ne means ni.
Nehe aniti. Nehe aniti, ni, he will become. Then also you will have gam only. So you have a problem there. So here what will happen? The form is gamayati. Gamayati. Gamayati only, not gamayati. So, the, Mitam rasvaha ityanena. mitam rasvaha. From that, gam will become gam. Gam will become, yes. So Nijanta Kartari, so the Nijanta Rupam is Gami. Gam plus, which become Upadayaha Vruddhihi Bhavati Gami iti Rupam. And later, Mitam Rasvaha, we have seen. Mitam, remember that sutra? Mitam, Yes. Mitam referring to, the Dhatupata itself we have seen. Like, you can see, this is some. Nekhe aniti will not apply here. This is Nekhe aniti, ni will go, but here, Mitam Rasvaha. Mitam. 6. One is that is one mitsangikasya. Mitsanya is given. Angasya upadavarnasya nish pratyaya pare. Dhatupata, we have seen, we will see maybe later. The next class we will see. So mitsangika dhatunam upadavarnasya nish pratyaya pare rasvaha adeshah bhavati. Gatade mitaha. That is what I was looking for. Gatadi gana. Gatadi antargana. So Gatadeha mitaha. You can enjoy the sanya mitaha. Mitaha is a sanya. So Nyapadeha api also mitaha. Nyapadeha in Chudadigana. Gatadeha in the Dvadigana. So Dvadigana Datavaha Gatadeha. So Tatra Gam Dhatu Asti Tamrasvatena Sutra Vrishpratya Pare Rasvaha Adesha Bhavatiya. This also we have seen. Yes, Forgotten in Ajanta we have seen. yes. Yeah, So we have therefore, seen that. Nekhanity is that is different. So therefore, Gami. Now Gami will become. He will not go. If he goes, we'll have problem. We will not have Gamayati. Yeah. May not have. Now it will happen under Karya. So may Gamayati. So Gamayati. Then it will become Agamayata. Gamayatu. Then Gamayat. Right? Gamaya. That's a form. Lakar. Karmani would be. Here we can say Karmani. Nekhe aniti. Gami plus yak plus te. I will do only lakara. Other thing forms I will not do. Here we can do. Here also, what will happen? Here yakara, adadatuka pratyaya, Valam. aniti, not take itagama. Therefore, here what will happen? Nekhe aniti, by that, ni will go. Also the rupam becomes mitam rasvaha also will apply. Mitam rasvaha is common. Gatadeha, mitam rasvaha, tena, gami will become gami. Then this ni also will go away because aniti, nekhe aniti, by the sutra, he also will go away. Therefore, gam. Now you see the rupam. Rupam will be same as the kartari, anyanta karmani rupa. Gamyate. So the form will be look same. Gamyate. Here also will become agamyata. Then gamyeta iti rupam samanam bhavati. Karmani. Understand? Yes. So the form will be same as karmani rupam. Kartari karmani sarvadhatuka rupam. So whatever the lakara, lat lakara, whatever lat lang lot ling, yani rupani karmani vartate anyanta rupani tadeva nyanta rupani api. Anyanta rupani gamyate agamyata ityadi. Nyanta rupani api tadeva. Same. Okay. Fine. Just to, we saw this before. Long back we took Dhatu and we did all the forms.
Anyway, this is Gam Dhatu one. You can take like this and read for the Dhatu. So it will help us to see the forms. And one more thing, Lep Pratyaya, Twa Pratyaya, did we do? No, not that. Twa Pratyaya will add. I've not added Twa. We add Twa also. Gam plus Twa, Gatva. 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 We are also same. Ita, Ta Pratyaya, Kit Pratyaya, therefore, Anusvarasya, Anunasikasya Lopaka Bhavati, Gatva. Lep will be Upasarga Purvaka. Gam. Gamya. Adi plus Gam plus Twa. Twa will be replaced by Gam. Lep. Lep Pratyaya. How? By the Sutra, Samase Ananj Purvaha. 7.3, 7.1. Yeah. 7.1 section Sutra is that also we saw Samase Ananj Purve Twa Lep. Remember the Sutra. It is in 7. 7.1. Yes. There it is, 7.130. 6.7. Samase Ananj Purve Twa Two Lep Twaha Sthane Lep Adesha Bhavati Ananj Purve. The compound when there is a nunch, there is no nunch. Ananj Purve. Nunch is not allowed. Then we have this form. Adigamya. Enaksharam Adigamya. Wow. Right? Okay. Shatranta also. Shatranta, we have seen elaborately here. Shatranta. Future tense also you will have this. Shatra. Shatra Shanaj. Together is called by the name Sat. Remember? Sat. Sat means not Brahma. Sat is a technical name given to Shatra Shanaj. So Ritaha Sattva, one sutram is there. By that, in future tense also Rit Lakara, Shatra can be used. Future participle. So what will be the future participle? Rit Shatra. I'm just writing Rit Shatra for understanding. What will be the form? Gam plus? Shyat. So here Gana Vikarana, Gam plus, see, future tense, see, the process step is like this. Gam plus Rit. Rit, what will happen? When Gam plus Rit Lakara follows, then Chetasi Litoho by the Sutra, Sya will come. Yes. Yeah. Generally, what we do, Gam plus Sarvadhatuka Pratyaya. Sarvadhatuka Pratyaya pare Gana Vikarana Bhavati. That's what we do, right? We write Sarvadhatuka Pratyaya. First we write, okay, we can say Lat. Lat means not Gana Vikarana will come. Lat is the Pratyaya follows depending on what the Pratyaya is. Because depending on what the Pratyaya is. Gam plus Laha. Laha is a Lakara. Lakara is a Pratyaya. And Lat Lakara we use. And Lat Lakara we know it is Sarvadhatuka. So corresponding to Purusha Vachana, Tip Pratyaya comes. Then Sarvadhatuka Pratyaya. Lat is of course Sarvadhatuka Pratyaya. But Sutra is not Lati Pare Shap Bhavati. Sutra says Sarvadhatike Pratyaya Pare. Sarvadhatike Pratyaya Pare. And Lat is nothing but Lakara, represents Dasya. Lakarasya Tiptasi Iti Pratyaya Bhavanti. Therefore, Lat when we say, second step is Tip Pratyaya, corresponding to Purusha and Vachana. Then we have to apply the Sutra Sarvadhatike Kartari Shap will come. Whereas here, Gam plus Rit. Rit Pare Eva Sya Pratyaya Bhavati. Not a Rit should be replaced by Tip and then you bring in the Gana Vikarana. Litti, that's why Sitasi Litoho Sutram is there. Understand? That is why we loosely call it as Ardhadhatuka Lakara, future tense. Okay, now, what will happen? Shatra will come as replacement for Rit. So you will have At. Then, Gam plus Yat, Ardhadhatuka Pratyaya. Therefore, Paladi, It.
Why itagama comes? Parasmai padi shatru. Parasmai padi, dhatu is on it, but parasmai padeshu it bhavati. It's an exception. Therefore, gamish. Then kshatvam, sha. Gamishya plus at. You will have gamishyatu. Right? So gamishyat is the pratipadikam. You can decline. Gamisyan will become. It will be, the form would be Gamishan, Gamishanto, Oh, Gamishyantah. Gamishantaha. This is Nijan Shatru Rupam. Future participle. Strilinge, Gamishyanti, Gamishyantau, Gamishyantah. Strilinge, it will become Gamishan. Strilinge, what will happen? Tell me again. Gamisyan. Gamishyantau. Yo. Gamishanto. Gamishyantah. Okay, Gamisyan. but here, please see. Again, we have seen in the Shatranta detail. Gam plus Sya, that is Ishya, right? Plus At. Now, here, what will happen? Shapshanor Nityam, remember? Shapshanor Nityam, then Achi Nadyor Num. Same section here only. Definitely would have forgotten, but it's still okay. But try to remember. This we have seen. Shapshanor Nityam. That is for with regard to Shatra Pratyaya. Shanna. When Pratyaya. chi means E. Strilinga Pratyaya. When E follows the Shatranta, and E follows Shatra, and Shatra is when it is preceded by Shap or Shan, then Num is a must. And Va coming as Anuvritti for this Sutram, 80 Sutram, where it says At. At stands for Akara. So, Anga ending with Adantanga, Anga ending with Akara, followed by Shatru, followed by Shi. Then the Shatru will get Num optionally. That is why Tudadigana we have option form, remember? Similarly, here also happens to be the Adantanga. Gami plus Shya is Gamishya. So Gamishya is Adantanga with regard to Shatru. So when you add E, Ni Pratyaya. So Strilinga Pratyaya pare, Shatuhu, Num Bhavati. Num will come must when it is preceded by Shap or Shan. But here it is not Shap or Shan. It is At, Akara, Adantanga, not of Shap or Shan. Therefore, Num here is optional. Therefore, with Num, without Num, you will have two forms Strilinga, like Tudadigana. Understand? Okay. Therefore, you will have Gamishyati also is correct. Gamishyati, Gamishyatyo. All these things we have seen. Napumsakalinga, it would be like Jagat. Gamishyat. Oh, sorry. Gamishyat, Gamishyati. Gamishyati, Gamishyat. Gamishyati, Gamishyanti. This is Lit Shatru. Okay. Have I left out any other pratyaya? I think done all. Another pratyaya, okay, just maybe a new one, but it can still, but I have told you many times it's pratyaya. Trich, etc. Okay. Here itself, I will type. Tin pratyaya, Srilingi. It's a Krit pratyaya. Tin. Mati. Gum plus tin. Yeah, exactly. Like Matin. What will happen? It's a Kit pratyaya. Therefore, Anuswarasya, Lopaha Bhavati. So, Ga plus Ti, you will have Gati. So, Strilinga. Gati will be Srilinga. So, there is no Pullinga and all. Gati, Gatayaha. Understand?
gati gati gatayah, mati mati matayah iti rupam. What meaning this will come? Movement, bhave, gatihi. Then lyut pratyaya, there is also bhave you can take, becomes napumsakalinga. Bhave, lyut napumsakalinga, gamanam, movement. Okay, I think I've done many. One more thing you can do, but others I think don't know. What is that? Sananta. Sananta rupam. Sananta. Sananta rupani. Rupam would be, tell me. Okay, this we will learn. Others, don't worry, you will learn in detail. We're going to learn when we study Ashtadhyayi Pravesha, we will learn. But others you can tell. Jigamishati. Gum gum plus sa. Jigamishati. Jigamishati. Jigamishati will come. This is a anit So- dhatu. Aniti, angakaryam first. Angakarya. So what angakarya will happen? Any angakarya possible here? Gam dhatu. You No. tell ajgamam sani. Why no? Ajkamam sani. Yeah. Ajkamam sani. Achjanagamam sani. What will So happen? Dirgatvam will happen. Dirgatvam. Gam will Achjanam, particularly gum is there. Achjanagamam sani, right? Yes. So therefore, angakarya, aniti Gam. angakarya first. Gam, right? Hmm. Dirghatam bhavati. Bhavati or na bhavati? Bhavati, right? Halantascha will come. Sorry? So, Halantascha will come. No. but we are doing, see, gam dhatu is anit dhatu. But if you are doing parasmay then itagama will come. Isa will come. Isa will come. That's all. Gamerit Parasmaipateshu will apply. When you are doing parasmay itagama will come. When gam dhatu is atmanepadi, when it is atmanepadi, adi purvaka atmanepadi, there itagama will not come. So we have to do two things. Gam dhatu parasmepadi, therefore itagama. So therefore seti, what will happen? Dritvam and then Dritvam. Dritvam. Angakarya not possible now. Only when Jaladisan Yeah. follows, then Achuk Janagamam Sani we can apply. We cannot do it here. So therefore leave that out. Then do the Abhyasakarya. That's Aladisheshaha. Then Kuhoschuhu, which I did. Then Sanyataha, Ji. yeah. Sanyataha ji. Then So Ji, Jigamish. Then Shatvam will happen. Shatvam, Isa will Jigamisha. Shatvam. So Jigamisha is a Rupam. Jigamishati, Jigamisataha, Jiganishanti. This is Parasmepadi. Suppose Adi Purvaka Gam Dhatu San. Here it will be Atmanepadi. Therefore, Atmanepadi, it will be not it and it. Anit only. Therefore, here what will happen? Angakarya will happen. Aniti, Angakarya. So, Gam will become Gam. Then Gam Gam. You have seen this, right? Yeah. Aladishesha Ga. Then become Rasvaha Ga. Then Then goes to Rasvaha. Ja. Then become Ji. So same Sanyataha. Then what will happen next? Jigam. Jigam Anuswara. Jigam Sa. Anuswa. Jigam Sa. Then Te. Adi Jigam Sa Te. Yes or no? Yes. This is the Yes, Ji. Atmanepadi Rupam, therefore no Ittagama. Okay, I think we will stop here. So many things we saw. Okay, exercise we can do. Exercise part we'll do. Continue. Vibhakti Vallari, we started with this. So here you see, Saha Patam Patati, Saha Patam Patitavan, Saham Patam Patishyati, Patam Patatu, Patam Patitva Grigam Gatavan, Saha Patam Patitam Pustakam Srikatavan, Saha Patam Vilikya Lik Purvaka, Vipurvaka Lik Dhatu, Saha Patan Nidram Katvan. Just you see here, all the forms we don't we know? Yes, sir. So Patan Shatranta, Vilikya, Yeah. Levanta, Twa, Tum, Tumananta, Twanta, and Patishati, Lutlakara, Tavatu. And if we know this much itself is enough, but we know a lot.
Okay, so we will do like this. The other abhyasa lessons. Okay, let's stop here. This document I will send you. You can just go through. We will add more words here. Okay, we'll stop here. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Yes. Kritya, in fact, I have sent the notes. Sangamitra. My notes must be Ah. having. Yes, yes. Yes, Ji, you sent. It was written some 8 years ago. When it was written? It's about 2016 or 17. Always fresh, no? Okay. But one small improvement, you are a little familiar at least. At least Yes. You are able to use it, yes. Yeah. It's good. Yep. ಧನ್ಯವಾದ ಜಿ. we'll. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಶಂಜಿ. ಧನ್ಯವಾದ ಅಜ್ಜಿ.